गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा गङ्गा पापं पापं शशी तापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः।